राक्षै नमः। सवे ऊर्जाय नमः। सवे वीरमोचनाय नमः। सवे ओं स्कोदरी नमः। सवे लहजीवाय नमः। सवे ओं कृष्णाय नमः। सवे ओं भानुरामाय नमः। सवे ओं षष्ठे नमः। सवे ओं राक्षै नमः। सवे ओं स्कन्दाय नमः। सवे ओं शिवप्रियाय नमः। सवे ओं कपालस्थाय नमः। सवे ओं कक्षे नमः। सवे ओं नित्ये नमः। सवे ओं निन्ये नमः। सवे ओं मोदिकाय नमः। सवे दासहस्ताय नमः। सवे दण्डहस्ताय नमः। सवे ओं चण्डाय नमः। सवे चण्डविक्रमाय नमः। सवे ओं सिंहे नमः। सवे पापमित्रे नमः। सवे ओं आद्यै नमः। सवे ओं ऋषिमन्ये नमः। सवे ओं साध्याय नमः। सवे ओं गर्भवृक्षाय नमः। सवे ओं समस्ताय नमः। सवे आन्तरमालिन्ये नमः। सवे स्थूलकेश्ये नमः। सवे पुरुषे नमः। सवे सर्पस्यै नमः। सवे रोहणाय नमः। सवे दन्तस्यै नमः। सवे ओं दुर्श्वासिने नमः। सवे ओं व्योमेकचरणदुषाय नमः। ओं तामिन्ये नमः। सवे ओं कृष्णनिष्ठे नमः। सवे भूतर्ये नमः। सवे स्थूलनाशिकाय नमः। सवे प्रभाय नमः। सवे बालकश्ये नमः। सवे भार्गर्ये नमः। सवे कृष्णाय नमः। सवे काकाशाय नमः। सवे कामाक्षे नमः। सवे दुर्गाक्षे नमः। सवे लोचनाय नमः। सवे स्थापयामि प्रतिष्ठिता वरदा भवत रोगनशेषा न पश्यतोष्टा रुष्टा तु कामा सकलान् भीष्टा त्वामाश्रितानां विपन्नराणा त्वमाश्रिताः न विपन्नराणा त्वामाश्रिताय श्रयरां प्रयान्ति त्वामाश्रिताय श्रयरां प्रयान्ति भगवते गजाननानि महाकाली महालक्ष्मी महात्रिगुणात्मिका स्वरूपिणी योगिनी देवताभ्यो नमः। नमस्कारान् समर्पयामि। अनेन पूजनेन योगिनी देवता प्रियतां नमः। भैरव देवतानां आवाहनं नीलकण्ठ भैरवाय नमः। विशाल भैरवाय नमः। अनंत भैरवाय नमः। मनुरो भैरवाय नमः। सचंद भैरवाय नमः। अष्टांग भैरवाय नमः। गेचर भैरवाय नमः। संहार भैरवाय नमः। निरुप भैरवाय नमः। विरूपाक्ष भैरवाय नमः। प्राणरुद्र भैरवाय नमः। भैरवाय भैरवाय नमः। प्रचंड भैरवाय नमः। जय भैरवाय नमः। अनंत भैरवाय नमः। रामक भैरवाय नमः। नमः। कुलबाल भैरवाय नमः। चंडबाल भैरवाय नमः। गजाबाल भैरवाय नमः। रक्तांग भैरवाय नमः। एकावीक्षण भैरवाय नमः। अरुण भैरवाय नमः। रामाय भैरवाय नमः। जलनेत्र भैरवाय नमः। चंद्रनाथ भैरवाय नमः। रुद्रपितामह भैरवाय नमः। विष्णु भैरवाय नमः। ब्रह्मनाथ भैरवाय नमः। भूतनाथ भैरवाय नमः। श्रवण भैरवाय नमः। जयनेत्र भैरवाय नमः। त्रिपुरांतक भैरवाय नमः। नंद भैरवाय नमः। सर्वप्रकाश भैरवाय नमः। शशिशेखर भूषण भैरवाय नमः। सर्वभूतहृदय भैरवाय नमः। दोषनायक भैरवाय नमः। शंकर भैरवाय नमः। मुक्ति मुक्तिपद भैरवाय नमः। मालामणि भैरवाय नमः। महेंद्र भैरवाय नमः। राम भैरवाय नमः। दक्षिणमुख भैरवाय नमः। भीषण भैरवाय नमः। क्रोध भैरवाय नमः। सूक्ष्म पतिदायक भैरवाय नमः। वदनं भूमिकं पायमानं सं सं संहारमूर्ते शिरमुकुटजटा शेखरं चन्द्रबिम्बं धनं धनं दीर्घकायं बिभ्रतनकमलं चोररेखापहारं पां पावं पापनाशं प्रणतसकलं तेजवं क्षेत्रपालम् करिष्ये। ब्रह्मणे नमः। सोमाय नमः। ईशानाय नमः। वीराय नमः। वीराय नमः। यमाय नमः। निरुक्तये नमः। वरुणाय नमः। वायवे नमः। अष्टवसुभ्यो नमः। एकादशरुद्रेभ्यो नमः। द्वादशादित्येभ्यो नमः। अश्वेभ्यां नमः। सप्तत्रकविश्वेभ्यो देवेभ्यो नमः। सप्तयक्षेभ्यो नमः। भूतनागेभ्यो नमः। निर्वास्वरेभ्यो नमः। स्कन्दाय नमः। नन्दीश्वराय नमः। सूर्यमहाकालाभ्यां नमः। दक्षादिसप्तगणेभ्यो नमः। दुर्गाय नमः। विष्णवे नमः। सदाशयनमित्रेभ्यो नमः। नित्यरोगाभ्यां नमः। स्वामिने नमः। मदभ्यो नमः। गुरुभ्यो नमः। देव्ये नमः। गङ्गादिनदिभ्यो नमः। सप्तसागरेभ्यो नमः। देव्ये नमः। वेदाय नमः। केशवाय नमः। वज्राय नमः। शक्तये नमः। दण्डाय नमः। गङ्गाय नमः। नारायणाय नमः। अंकुशाय नमः। गौतमाय नमः। भरद्वाजाय नमः। विश्वामित्राय नमः। कश्यपाय नमः। सर्वज्ञाय नमः। वैनायक्यै नमः। ओम पूर्णपीठाय नमः। ओम ओम पूर्णपीठाय नमः। मां कां पीठरूपाय नमः। पीठाय नमः। मां मातृपीठाय नमः। जं जालंधरपीठाय नमः। ओम कोल्हापुरपीठाय नमः। ओम पूर्णगिरिपीठाय नमः। ओम कोल्हापुरपीठाय नमः। ओम कोल्हागिरिपीठाय नमः। ओम कामरूपपीठाय नमः। ओम गुरुवे नमः। परम गुरुवे नमः। परमेष्टि गुरुवे नमः। गुरुभक्ताय नमः। माता पितृभ्यां नमः। उपमन्यु नारद शनक व्यासादिभ्यो नमः। ओम गणपतये नमः। ओम दुर्गाय नमः। ओम सरस्वत्यै नमः। ओम चक्रपालाय नमः। ओम मंडुकाय नमः। ओम आधारशक्त्यै नमः। ओम कृत्यै नमः। ओम काम कालाग्निरुद्राय नमः। ओम आदिकुर्माय नमः। ओम अनंताय नमः। ओम आदिवराय नमः। ओम पृथव्यै नमः। ओम अमृतवर्णाय नमः। ओम रत्नदीपाय नमः। ओम हिमगिर्यै नमः। ओम नन्दद्याय नमः। ओम कल्पवृक्षाय नमः। ओम मणिभूतलाय नमः। ओम दिव्यमण्डपाय नमः। ओम स्वर्णवेदिकाय नमः। ओम रत्नसिंहाय नमः। ओम धर्माय नमः। ओम ज्ञानाय नमः। ओम वीराय नमः। ओम ऐश्वर्याय नमः। ओम अर्धमाय नमः। ओम अज्ञानाय नमः। ओम वैराग्याय नमः। ओम महेश्वर्याय नमः। ओम सत्वाय नमः। ओम आत्मने नमः। ओम रजसे नमः। ओम तत्त्वदात्मने नमः। ओम तमसे नमः। ओम महात्मने नमः। ओम सोममण्डलाय नमः। ओम सूर्यमण्डलाय नमः। ओम मणिमण्डलाय नमः। ओम मायातत्त्वाय नमः। ओम विद्यातत्त्वाय नमः। ओम सत्त्वाय नमः। ओम ब्रह्मणे नमः। ओम महेश्वराय नमः। ओम आत्मने नमः। ओम अंतरात्मने नमः। ओम परमात्मने नमः। ओम जीवात्मने नमः। ओम ज्ञानात्मने नमः। ओम नंदाय नमः। ओम लीलाय नमः। ओम पद्माय नमः। ओम महापद्माय नमः। ओम रत्नेभ्यो नमः। ओम केसरेभ्यो नमः। ओम कं करणिकाय नमः। ओम नमः। ओम नमः। ओम नमः। ओम प्रिये नमः। ओम नमः। ओम भीमाय नमः। ओम कालिकाय नमः। ओम अमर्ये नमः। ओम कल्ये नमः। ओम श्री महाकाल्ये नमः। ओम श्री महालक्ष्मी नमः। ओम सरस्वत्यै नमः। ओम गुरुवे नमः। ओम गुरुवे नमः। ओम गुरुवे नमः। ओम परमेष्टि गुरुवे नमः। ओम हृदयाय नमः। ओम दर्शय नमः। ओम शिवाय नमः। ओम मंगलाय कवचाय नमः। ओम चरित्रत्रयाय नमः। ओम क्लीं क्लीं चमुण्डेश्वराय नमः। ओम सावित्र्या सावित्र्यत्रे नमः। ओम श्रिया विष्णवे नमः। ओम सह शिवाय नमः। ओम स्नेहाय नमः। ओम महेशाय नमः। ओम नंदजाय नमः। ओम नंददिकाय नमः। ओम शाकंभर्यै नमः। ओम दुर्गाय नमः। ओम ब्रह्माय नमः। ओम ब्राह्मर्यै नमः। ओम ब्राह्म्यै नमः। ओम महेश्वर्यै नमः। ओम कुमार्यै नमः। ओम श्वेतमुण्डाय नमः। ओम विष्णुमायाय नमः। ओम चेतनाय नमः। ओम सावित्र्यै नमः। ओम सावित्र्याय नमः। ओम शिवाय नमः। ओम छायाय नमः। ओम शक्तये नमः। ओम कृष्णाय नमः। ओम शान्त्यै नमः। ओम सत्याय नमः। ओम लज्जाय नमः। ओम शान्त्यै नमः। ओम श्रद्धाय नमः। ओम शान्त्यै नमः। ओम लक्ष्मीय नमः। ओम कृत्यै नमः। ओम कृत्यै नमः। ओम कृत्यै नमः। ओम स्मृत्यै नमः। ओम प्रियाय नमः। ओम सत्याय नमः। ओम पुष्ट्यै नमः। ओम मातृभ्यो नमः। ओम भ्रान्त्यै नमः। ओम गणपतये नमः। ओम चक्रपालाय नमः। ओम पटुकाय नमः। ओम योगिन्यै नमः। ओम इन्द्राय नमः। ओम अग्नये नमः। यम यमाय नमः। शं निरुत्तये नमः। ओम वरुणाय नमः। ओम वायवे नमः। ओम सोमाय नमः। ओम ईशानाय नमः। ओम ब्रह्मणे नमः। ओम अनंताय नमः। ओम वज्राय नमः। ओम शक्तये नमः। ओम दण्डाय नमः। ओम खड्गाय नमः। ओम पाशाय नमः। ओम अंकुशाय नमः। ओम गदाय नमः। ओम त्रिशूलाय नमः। ओम पद्माय नमः। ओम चक्राय नमः। कादम्बरी देव्यै नमः। दुर्गादेव्यै नमः। करालदेव्यै नमः। रक्ताक्षी देव्यै नमः। रक्ताक्षी देव्यै नमः। रक्ताक्षी देव्यै नमः। यक्षिणी देव्यै नमः। स्थापयामि। तलवार नाही, तलवार आहे। स्वरूपिण्यै खड्गाय नमः। भगवती अन्नपूर्णादेव्यै नमः। पाद्यपर्घ्यमाचमनीयं स्नानं वस्त्रम् उपवस्त्रं यगरोपविदं चन्दनम् अक्षतं पुष्पं धूपं दीपं नैवेद्यं दक्षिणापदक्षिणाम् आरार्तिक्यमन्त्रपुष्पाञ्जलि विषयसार्घं सकलोपचारार्धे गन्धाक्षतपुष्पाणि समर्पयामि। खड्गां जगर्गदे सुजावपरिकान् शूलं भूषुण्डिं शिरा शङ्खं सन्दधिं करे श्रीराम सर्वाङ्गभूषावृता। लीलास्मद्यतिमास्य पाददशकां सेवे महाकालिका यामस्वपिते हरौ कमलनौ अन्तं वदो कैतवः। शक्तिदेव्यै नमः। महाकाल्यै महालक्ष्मी।